ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಗರುಡ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗರುಡ ದಂಡಕ ಮಂತ್ರ ಮತ್ತು ಈ ಮಂತ್ರವು ಅಷ್ಟು ಸುಲಭವಾಗಿ ಸಿಗುವುದಿಲ್ಲ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ 21 ದಿನಗಳ ಕಾಲ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಅಶುಭ ಅನ್ನುವುದು ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ. ನಕಾರಾತ್ಮಕ ಯೋಚನೆಗಳು ದೂರವಾಗುತ್ತವೆ, ಪಾಪವು ನಾಶವಾಗುತ್ತದೆ, ಸಮೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸುಖ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಮಧುಮೇಹವನ್ನು ಹತೋಟಿಗೆ ತರಲು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. 2 ಬಾದಾಮಿಯನ್ನು ರಾತ್ರಿಯ ಸಮಯದಲ್ಲಿ ನಿಂಬೆಹಣ್ಣಿನ ರಸದಲ್ಲಿ ನೆನೆಸಿ ಇಡಿ. ಮರುದಿನ ಬೆಳಿಗ್ಗೆ ಬರೀ ಈ 2 ಬಾದಾಮಿಯನ್ನು ತಿನ್ನಿ. ಈ ರೀತಿ ಒಂದು ದಿನವೂ ಬಿಡದೆ 1 ತಿಂಗಳ ಕಾಲ ಈ ಬಾದಾಮಿಯನ್ನು ಸೇವಿಸಿದರೆ ರಕ್ತದಲ್ಲಿರುವ ಸಕ್ಕರೆ ಅಂಶವು ಹತೋಟಿಗೆ ಬರುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಗರುಡ ದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಷಟ್ತ್ರಿಂಶದ್ಗಣಚರಣೋ ನರಪರಿಪಾಟೀ ನವೀನಗುಂಭಗಣಃ ವಿಷ್ಣುರಥದಂಡಕೋಯಂ ವಿಫಟಯತು ವಿಪಕ್ಷವಾಹಿನೀ ವ್ಯೂಹಂ. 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 ಷಟ್ತ್ರಿಂಶದ್ಗಣಚರಣೋ ನರಪರಿಪಾಟೀ ನವೀನಗುಂಭಗಣಃ. विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः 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 विष्णुरथ दण्डकोऽयं विफटयतु। विपक्षवाहिनी व्यूहम्। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु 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 विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36गणचरणो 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 नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विफटयतु विपक्षवाहिनी व्यूहम्।